सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। देवलोके इन्द्रसभा प्रवर्तमाना आसीत्। तदा काचित् चर्चा आगता, लोके वीरेषु श्रेष्ठः कः इति। तदवसरे देवेन्द्रः अवदत्, वर्धमाननामा भूलोके तिष्ठति, सः एव वीरेषु श्रेष्ठः इति। स तु कश्चन बालः इति उपेक्षया अवदत् सङ्गमः नाम देवपुरुषः। तदा इन्द्रेण उक्तं, बालस्यापि तस्य शौर्यं तु असाधारणं, यदि इच्छा तर्हि भवन्तः तं परीक्षितुम् अर्हन्ति। अहमेव तस्य परीक्षणं करिष्यामि इति अवदत् सङ्गमः। ततः सः सर्परूपं धृत्वा भूलोकं गतवान्। यत्र वर्धमानः मित्रैः सह उद्याने क्रीडन् आसीत्, तत् उद्यानम् अगच्छत् सः। आगच्छन्तं सर्पं दृष्ट्वा सर्वे बालाः भीताः। अहो सर्पः, घोरसर्पः इति आक्रोशन्तः ते सर्वे ततः धावनम् आरब्धवन्तः। किन्तु वर्धमानः तु तं दृष्ट्वा अपि धावनचिन्तनम् अकृत्वा धैर्येण स्थितवान् आसीत्। मा धावत, अहं एतं निग्रहीष्यामि इति वदन् सः मित्रेषु धैर्यं पूरयितुं प्रायतत। सर्पः तु फूत्कुर्वन् वर्धमानसमीपम् आगतः। वर्धमानः सर्पं सकृत् तीक्ष्णदृष्ट्या अपश्यत्। ततः सः दक्षिणहस्तेन फणायाः अधोभागं गृहीत्वा पादं तस्य पुच्छभागस्य उपरि संस्थाप्य बलात् तस्य कण्ठभागं निपीडितवान्। तस्य ग्रहणात् मुक्तिं प्राप्तुं सर्पः बहुधा प्रायतत। जिह्वया दंष्टुम् अपि प्रायतत। किन्तु वर्धमानेन कण्ठभागः एव दृढतया गृहीतः आसीत् इत्यतः दंष्टुं पुच्छेन प्रहर्तुं वा न शक्तं सर्पेण। स्वस्य पराजयम् अङ्गीकृत्य सङ्गमः सर्परूपं परित्यज्य नैजरूपेण प्रत्यक्षीभूय, वर्धमान, अपूर्वः अस्ति तव पराक्रमः, बालस्यापि तव शौर्यम् असाधारणं, त्वं महावीरः असि इत्यत्र नास्ति एव सन्देहः इति उक्त्वा आशिषा अनुगृह्य देवलोकं प्रति गतवान्। तस्मात् एव दिनात् आरभ्य वर्धमानः महावीरः इति ख्यातिं प्राप्नोत्।